मूकपञ्चशती पादारविन्दशतकं श्लोकास् 81 to 90। समस्तैः संसेव्यः सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्री सुललितविपञ्चीकलरवैः भवत्या बिन्दानो भवगिरिकुलं जुम्बिततमो कलद्रोही मातः चरणपुरुहूतो विजयते वसन्तं भक्तानाम् अपि मनसि नित्यं परिलसद् घनच्छायापूर्णं शुचिमपि नृणां तापशमनं न केन्दुज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमामः कामाक्ष्याः चरणमधिकाश्चर्यकरणं कवीन्द्राणां नाना भणितिगुणचित्रीकृतवचः प्रपञ्चव्यापार प्रकटनकला कौशलविधिः अधः कुर्वन्नब्जं सनकभृगुमुख्यैर्मुनिजनैः नमस्य कामाक्ष्याः चरणपरमेष्ठी विजयते भवत्या कामाक्षी स्फुरितपदपङ्केरुहभुवां परागाणां पूरैः परिहृतकलङ्कव्यतिकरैः नतानाम् आमृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते तव त्रस्तं पादात् किसलयम् अरण्यान्तरमगात् परं रेखारूपं कमलममुश्रितमभूत् जितानां कामाक्षी द्वितयमपि युक्तं परिभवे विदेशे वासो वा चरणगमनं वा निजरिपोः गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा कटाक्षार्कज्योतिः शमितममता बन्धतमसः यतन्ते कामाक्षी प्रतिदिवसमन्तर्दृढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः जडानामपि यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्तक्ष्माभृद घुमघुमिततः सिन्धुप्रतिभटाः प्रसन्ना कामाक्षी प्रसभम् अधरस्पन्दनकलाः विभान्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विदददपि कामाक्षि चरणो भवत्यास्तद्रोहं भगवति किमेवं वितनुते यदत्यन्तं तां ह्यति अलसगतिवार्तस्वपि शिवे तदेतत् कामाक्षी प्रकृतिमृदुलं ते पदयुगं किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते मनोरङ्गे मत्के विबुधजनसम्मोदजननी सरागव्यासङ्गं सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षी प्रकटयतु नास्यप्रकरणं रणन्मञ्जीराते चरणयुगले नर्तकवधूः।